रामो राजमणि सदा विजयते रामं रमेशं भजे रामेनाभिहता निशाचरचमू रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दास्योऽस्मः रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरुत्यमुख्यं श्रीरामदूतं शरणं प्रपद्ये गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरो साईनाथ देवताभ्यो नमः। प्रातः पूजा परिपूर्णार्थे गन्धाक्षतपुष्पैः सम्पूज्य अथ धूपः वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः आग्रयः सर्वदेवानां धूपोऽयं प्रतिगुह्यताम् धूपमग्रापयामि दीपं दर्शयामि साज्जन्यवरदसंयुक्तं मन्निनायोजितं मया दीपं गृहाण देवेशो त्रैलोक्यतिमिरापः दीपं दर्शयामि अत उपहारनैवेद्यं निवेदयामि चतुरस्त्रमण्डलं कृतमा तदुपरि नैवेद्यपात्रं निधायेत् गायत्रीमन्त्रेण पात्रान् सम्प्रोक्षयेत् सत्यं मर्देन मर्घिञ्जामि नैवेद्यं निवेदयामि ॐ प्राणाय समाः ॐ अपानाय समाः ॐ व्यानाय समाः ॐ उदानाय समाः ॐ समानाय समाः ॐ ब्रह्मणे नमः। मध्ये पानीयं समर्पयामि पुनर्नैवेद्यं निवेदयामि ॐ प्राणाय समाः ॐ अपानाय समाः ॐ व्यानाय समाः ॐ उदानाय समाः ॐ समानाय समाः ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि हस्त